ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा मन्नाथ श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ओम शांति शांति शांति। सर्वेभ्यो मम नमस्काराः स्वागतं च। अस्माकं पंचमः पाठः एषः। षष्ठः पाठः वा? षष्ठः पाठः। श्वः षष्ठः पाठः इति अहं चिन्तयामि। The last one is fifth. अस्तु। यतोहि सत्यम्, अद्य अस्माकं षष्ठः पाठः अस्ति। तर्हि गतपाठे अस्माभिः किं किं चर्चितम् इति एकवारं संक्षेपेण स्मरामः। तत्र मुख्यतया विशेष्य विशेषणभावः इति कश्चन नूतनः विषयः अस्माभिः ज्ञातः। तत्र कः श्लोकः स्मर्तव्यः? यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य। विशेष्यपदस्य यद्वचनं या विभक्तिः यत् लिङ्गं भवति तदेव वचनं तदेव लिङ्गं सा एव विभक्तिः विशेषणस्य पदस्य अपि भवतु इति एषः श्लोकः अस्मान् बोधयति। तर्हि अस्माभिः 30 वाक्यानि पठितानि। तत्र उदाहरणानि, तानि सर्वाणि अपि उदाहरणानि प्रथमा विभक्त्यन्तानि आसन्। तदनन्तरं समस्या श्लोकः अपि दृष्टः। तत्र गौरीदेवी पार्वतीदेवी वर्षे एकं दिनं पतिमुखं पतिवक्त्रं न पश्यति, तत् कथं वा संभवति इति प्रश्नः। तस्य उत्तरम् अस्माभिः ज्ञातं यत् भाद्रपदमासे शुक्लपक्षे चतुर्थ्यां तिथौ तदा चन्द्रस्य दर्शनं न कर्तव्यम् इति काचित् प्रथा वर्तते। किन्तु यदि अस्माभिः सा प्रसिद्धा कथा श्रुता भवति चेत् तर्हि तत्र अस्माकम् उपरि दोषस्य आरोपः न भवति इति एका समस्या अपि अस्माभिः दृष्टा। पुनः एकः चाटुश्लोकः अपि अस्माभिः पठितः। यत्र कश्चन वरः आगच्छति, वधू व्याकरणविषये प्रश्नं करोति। विवाहार्थं वरः वध्वाः गुरुम् आगच्छति, तदा वधू किं करोति? व्याकरणविषये प्रश्नं पृच्छति। विहस्य इत्यत्र का विभक्तिः? तदा वरः वदति अत्र तु षष्ठी विभक्तिः रामस्य इति। तर्हि वधू अपरं प्रश्नं पृच्छति, विहाय इति पदस्य का विभक्तिः? तदा एषः वरः चिन्तयति विहाय रामाय चतुर्थी विभक्तिः। तदनन्तरं पुनः वधू पृच्छति अहम् इति पदस्य का विभक्तिः इति। तदा वरः चिन्तयति रामः रामौ रामाः रामम्, ओ रामम् इति द्वितीया विभक्तिः। तर्हि अहं, तत्रापि मकारः श्रूयते, तर्हि अहं पदम् अपि द्वितीया विभक्तिरूपम् अस्ति इति किं विश्वासेन वदति, धैर्येण वदति वरः। तदानीं वधू वदति यस्य विहस्य इति षष्ठी विभक्तिः, विहाय इति चतुर्थी विभक्तिः, अहम् इति द्वितीया, तस्य अहं कथं द्वितीया भवेयम् इति वधू वदति। तत्र विहस्य इति ल्यबन्तं पदम् अव्ययम् अस्ति, हसित्वा इति अर्थः। विहाय इति अपि अव्ययं पदम् अस्ति, त्यक्त्वा इति अर्थः। अहम् इति पदं तु सर्वैः ज्ञातमेव। अहम् अस्मत् शब्दस्य प्रथमा विभक्तिः एकवचनं। पुनश्च स्वाध्यायनिमित्तमपि तत्र व्यावहारिकशब्दाः, तत्र बन्धुत्वविषये कानिचन पदानि आवल्यां लिखितानि सन्ति अस्माकं परिचयग्रन्थे। स च परिचयग्रन्थः
सर्वेषां हस्ते भवतु परिचयग्रन्थः। अस्मात् ग्रन्थात् वयं किञ्चित् अद्य अवश्यं पठामः इति अस्माभिः गतसप्ताहे एते अंशाः अस्माभिः पठिताः। अस्तु, इदानीम् अहं स्क्रीन् शेर् करोमि। तर्हि अस्मिन् पाठे अद्यतनस्य पाठे के के विषयाः सन्ति इति किञ्चित् पश्यामः। स्क्रीन् शेर् कुत्र अस्ति, न दृश्यते। अत्र अस्ति स्क्रीन् शेर्। स्क्रीन् शेर् विंडो परिचयः एंटायर स्क्रीन् इत्येव करोमि, तदा दृश्यते। अस्तु, सर्वे द्रष्टुं शक्नुवन्ति इति अहं चिन्तयामि। ततः पूर्वम् एतदपि चालयामि, तदा लेखनार्थम् अहम् अवकाशं प्राप्नोमि। डेस्क्टाप् तत्र एषः एतत् द्रष्टुं शक्नुवन्ति किल। अस्तु, तर्हि अस्माकं षष्ठः पाठः एषः। तत्र वयमिदानीं किञ्चित् वदामि। कृश इति विशेषणं पदमस्ति, तस्य त्रिषु लिङ्गेषु रूपाणि भवन्ति। कृशः, कृशा, कृशम् इति। मधुर इत्यस्य अर्थः प्रियः इति। तत्र त्रिषु लिङ्गेषु रूपाणि मधुरः, मधुरा, मधुरं। किन्तु कोशे मधुररसः इति अपि अर्थः दत्तः। तस्य पदमस्ति मधुरः इति पुल्लिङ्गपदं। यदा मधुरः इति पुल्लिङ्गं पदमस्ति, तस्य अर्थः मधुररसः। अस्माकं तत्र 6 रसाः सन्ति, तेषु मधुर अपि कश्चन रसः। किन्तु यदि विशेषणम् अस्ति तदा प्रियः इति अर्थः। प्रायः भवन्तः सर्वे जानन्ति मधुराष्टकम् इति किञ्चन स्तोत्रम् अस्ति, मधुराष्टकम्। तत्र कृष्णपरमात्मनः वर्णनं क्रियते। अधरं मधुरं, वदनं मधुरं, सर्वमपि प्रियम् अस्ति इति तत्र अर्थः। अनन्तरं कदाचित् मधुराष्टकं भवन्तः सर्वे पश्यन्तु। तत्रापि विशेष्य विशेषणभावस्य निरूपणं सम्यक् कृतमस्ति। तत्र सर्वाणि पदानि विशेष्य विशेषणभावम् अनुसृत्य एव सन्ति। मधुराष्टकम्। अस्तु, विशाल इत्यस्य अर्थः विस्तृतम् इति। तस्यापि त्रिषु लिङ्गेषु रूपाणि विशालः, विशाला, विशालं। सूक्ष्म इत्यस्य अर्थः अणुः, स्तोकः, अल्पः इति अर्थः। सूक्ष्मः, सूक्ष्मा, सूक्ष्मम्। तदनन्तरं सर्वे अपि वाक्यानि रचितवन्तः। तत्र अहम् एतद् दृष्टवान् यत् आधिक्येन, एवमेव सर्वे कृतवन्तः इति न वदामि, आधिक्येन सरलानि वाक्यानि बालवत् लिखितानि। तत्र कानि क्रियापदानि प्रयुक्तानि? अस्ति, सन्ति, भवति, भवन्ति इति सामान्यानि क्रियापदानि। इतोपि किञ्चित् विचिन्त्य नूतनानि क्रियापदानि उपयुज्य वाक्यरचना कर्तव्या। तदा एव अस्माकं ज्ञानवर्धनं भवति। नो चेत् सर्वदा बालकः अस्ति, उत्तमः बालकः अस्ति, उत्तमाः बालकाः सन्ति। लघुवाक्यं, सरलं वाक्यं पर्याप्तं। प्रवेशस्तरे एतादृशानि वाक्यानि उत्तमानि। इदानीं तु वयं द्वितीयस्तरे स्मः। तर्हि इतोपि प्रयत्नेन, इतोपि विचिन्त्य नूतनानि क्रियापदानि उपयुज्य वाक्यरचना कर्तव्या किल। वयं पठितवन्तः 30 वाक्यानि। तत्र एतानि नूतनानि क्रियापदानि पठितानि। वेपते, कंपते, बिभेति, शेते, तरति, विराजते, विकसति। सर्वदा नूतनानि क्रियापदानि प्रयोक्तव्यानि इति लक्ष्यं भवति। किं नूतनं, किं नूतनं पदम् उपयुज्य अहं वाक्यरचनां करोमि, किं नूतनं क्रियापदम् अत्र भवतु, कः नूतनः धातुः इति विचिन्त्य तदा एव अस्माकं पदसम्पत्तिः वर्धते। अस्तु, एतावत् पर्यन्तं प्रश्नः अस्ति वा कस्यचित्? किमपि प्रष्टव्यं वा अत्र गृहपाठस्य विषये, गृहकार्यस्य विषये? गृहकार्यस्य विषये अस्तु। नागरत्ना भगिनी अस्तु, थम्स् अप् कृतवती। साधु। तर्हि अनुवर्तनं करोमि।
अग्रे गच्छामः। तत्र व्यावहारिकशब्दाः इति अहं किम् उक्तवान्? स्वाध्यायः इति। तर्हि एतानि पदानि भवद्भिः पठितानि वा? देवरः इत्यस्य कः अर्थः? देवरः गंडन सहोदर देवर देवरः हिंदी में देवर हेंडतिय सहोदर अथवा गंडन सहोदर कः वदति? नागरत्न गंडन सहोदर देवर देवरः गंडनः। तर्हि पत्युः भ्राता इति लिखामि वा? पत्युः भ्राता इति। अस्तु। याता कः अर्थः? याता सिस्टर ओरगित्ति गंडन सहोदरन हेंडति। वेरी गुड। तर्हि पत्युः सहोदरस्य जाया इति लिखामि। जाया नाम भार्या इत्येव। साधु। ननान्दा गंडन हस्बैंड सिस्टर गंडन सहोदरी। वेरी गुड। तर्हि पत्युः सहोदरी। वेरी गुड। विमाता मलताई। अहम् अन्या माता इति लिखामि। भवतु। पितृव्यः अंकल अंकल चिक्कप्पा। वेरी गुड। चिक्कप्पा दोड्डप्पा दोड्डप्पा चिक्कप्पा। पितुः भ्राता इति लिखामि। पितुः भ्राता। भागिनेयः सहोदरीय मग सहोदर्याः। सहोदरी इति नदी शब्दवत्। सहोदरी षष्ठी विभक्ति रूपं सहोदर्याः। सहोदर्याः पुत्रः। साधु। उत्तमम्। यत्र यत्र अहं किं स्वाध्यायः इति लिखामि तत्र भवद्भिः अवश्यं स्वाध्यायः कर्तव्यः। अहम् अग्रिमे पाठे प्रश्नान् पृच्छामि। अस्तु। अग्रे गच्छामः। इदानीं भवन्तः ग्रन्थं पश्यन्तु। आङ्ग्लग्रन्थे पेज् नम्बर् 12। कन्नडग्रन्थे पुटस्य संख्यां न जानामि। आङ्ग्लग्रन्थे पेज् नम्बर् 12 अस्ति। लेखनी कुत्र गता? एकनिमिषम्। अत्रैव अस्ति। तर्हि रूपालक्ष्मी भगिनी पाठे अस्ति चेत् सुभाषितम् एकवारं पठतु भगिनी। रूपालक्ष्मी भगिनी। हरि ओम महोदय। सुभाषितं पठतु भगिनी। आशाया ये दासास्ते दासा सर्वलोकस्य आशा येषां दासी तेषां दासायते लोकः। साधु। तर्हि अत्र पद विभागं कुर्मः। अत्रैव पत्रे अपि अहं लिखितवान्। पठति वा भगिनी? भवती एव पठतु। कानि कानि पदानि सन्ति अत्र? अत्रैव आशयाः पदविभागम्। आशयाः आशायाः आशायाः ये दासाः ते दासाः सर्वलोकस्य आशा येषां। अत्र विसर्गः अस्ति। आशाः। नास्ति महोदय ग्रन्थे। पदविभागे आम् सत्यं सत्यम्। अहं दोषं कृतवान्। क्षम्यताम्। अस्तु। तदेव समीचीनम्। आशा तत्र विसर्गः न भवेत्। सत्यम्। अग्रे भगिनी। येषां दासी तेषां दासायते लोकः। उत्तमम्। इदानीं पदविभागः कृतः चेत् अग्रिमं सोपानं भवति
प्रतिपदस्य कः अर्थः इति तदहं वदामि। आशा, आशा इत्युक्ते डिसैर्, होप् इति आङ्ग्लभाषायाम् अर्थः अस्ति। किन्तु अत्र आशा इति पदस्य कः अर्थः इत्युक्ते तीव्राकाङ्क्षा, तीव्रा आकाङ्क्षा, इंटेन्स् डिसैर् इति तीव्राकाङ्क्षा। अत्र षष्ठी विभक्ति रमा शब्दवत् आशायाः, अतः अहं लिखितवान् तीव्राकाङ्क्षायाः इति अर्थः। अस्माकं ग्रन्थे तु आङ्ग्लभाषया वा कन्नडभाषया वा अर्थः अस्ति, अस्माकं संस्कृतज्ञानमपि भवतु इति अत्र अहं पत्रे टिप्पण्यां संस्कृतपर्यायपदं लिखितवान्। ये नाम ये जनाः, दासः नाम सेवकः, ते नाम ते जनाः, दासाः, दासः इत्यस्य अपरं पर्यायं पदमस्ति भृत्यः, तर्हि अत्र भृत्याः इति। सर्वलोकस्य नाम सर्वप्रपञ्चस्य आशाः तीव्राकाङ्क्षाः येषां नाम येषां जनानां, दासी इत्यत्र स्त्रीलिङ्गं पदम्, अतः अहं सेविका इति लिखितवान्। तेषां, तेषां नाम तेषां जनानां दासायते, दासायते इति अत्र क्रियापदमस्ति। अस्य क्रियापदस्य किं कः अर्थः? दासवत् आचरति। अस्मिन् विषये किञ्चित् अधिकम् अग्रे ज्ञास्यामः। दासायते नाम दासवत् आचरति, लोकः प्रपञ्चः इति प्रतिपदम् अर्थः। इदानीम् अन्वयं पश्यामः। अतीव सरलं किन्तु गभीरं सुभाषितं। ये आशायाः, तीव्राकाङ्क्षायाः, तृष्णायाः दासाः भवन्ति, ते जनाः सर्वलोकस्य दासाः। किन्तु येषां जनानाम् आशा दासी भवति इत्युक्ते ते आशायाः नियन्त्रणं कुर्वन्ति। दे हैव कंट्रोल ओवर देयर डिजायर्स। तस्मिन् अर्थे अत्र दासी इति उक्तं। कश्चन दासः अस्ति चेत् सः दासः कस्य वचनानि अनुसरति? स्वामिनः वचनानि अनुसरति। दासी एव तथैव आचरति। तर्हि यस्य जनस्य दासी सेविका आशा अस्ति इत्युक्ते एषा आशा स्वयं न किमपि करोति, यथा स्वामी वदति तथैव एषा आशा व्यवहारं करोति। येषां जनानाम् आशा दासी, तेषां जनानां लोकः सर्वोऽपि प्रपञ्चः दासायते, दासवत् आचरति इति अर्थः। तत्र ग्रन्थे तात्पर्यम् इति लिखितं। रूपालक्ष्मी भगिनी एकवारं पठति वा? ग्रन्थे आङ्ग्लभाषया यत् तात्पर्यं लिखितमस्ति। दृश्यते महोदय। मम पत्रे नास्ति, परिचयग्रन्थे अस्ति तत्। ग्रन्थः अस्ति भवत्याः पार्श्वे? तात्पर्यं कन्नड भाषा अस्ति चेत् तदेव पठतु, आङ्ग्लभाषा अस्ति तथापि शक्यते। कन्नडभाषा अस्ति, तदेव पठतु भगिनि। ಲೋಕದಲ್ಲಿ ತೀರ್ಥಕ್ಷೇತ್ರಗಳ ದರ್ಶನವು ಪುಣ್ಯ तद् न, पूर्वतनं सुभाषितं, प्राक्तनं सुभाषितम्। आशायाः ये दासास्ते तस्य तात्पर्यम्। ಓ ಸಾರಿ. ಯಾರು ಬಯಕೆಗಳಿಗೆ ದಾಸರಾಗಿರುತ್ತಾರೆಯೋ ಅವರು ಎಲ್ಲರಿಗೂ ದಾಸರಂತೆ ಇರಬೇಕಾಗುತ್ತದೆ. ಯಾರಿಗೆ ಆಸೆಯೇ ದಾಸಿಯೋ ಅವರಿಗೆ ಎಲ್ಲರೂ ದಾಸರಾಗುತ್ತಾರೆ. तर्हि अत्र किञ्चित् विरामं स्वीकुर्मः। कोऽपि प्रश्नः अस्ति वा अस्मिन् भागे, प्रथमे सुभाषिते? प्रश्नः नास्ति इति मन्ये। तर्हि अग्रे गच्छामः। अत्र दासायते इति एकं पदम् अस्माभिः अवलोकितं। ग्रन्थे नास्ति, किन्तु किञ्चित् अधिकं बोधयितुम् इच्छामि, अतः अत्र विशेषांशः इति अहं लिखितवान्। दासायते, अत्र कश्चन प्रत्ययः अस्ति। अयं नूतनः प्रत्ययः अस्माकं कृते। कै
क्यै इति प्रत्ययः क्यै इति अत्र लिखितम् अस्ति क्यै इति प्रत्ययः प्रत्ययस्य एकः गणः अस्ति सनादिप्रत्ययाः इति सन् आदिप्रत्ययाः इति तेषु सनादिप्रत्ययेषु एषः अन्यतमः प्रत्ययः क्यै क्यै इति प्रत्ययः अत्र कथं परिवर्तनं भवति इति पश्यामः दासः प्लस क्यै प्रत्ययः तस्य रूपं भवति दासायते आत्मनेपदी रूपं दासायते दासायेते दासायन्ते तद्वत् लट् लकारे सर्वेषु लकारेषु अपि रूपाणि भवन्ति किन्तु दासायते इति पदस्य कः अर्थः दासः इव आचरति कः दासः इव आचरति अस्मिन् सुभाषिते लोकः दासः इव आचरति इति वक्तुं लोकः दासायते इतोपि किञ्चित् पठामः अत्र अन्यानि उदाहरणानि सन्ति अत्र किम् अस्ति वाक्यं मूर्खः पण्डितायते मूर्खः पण्डितायते नाम कश्चन मूर्खः अस्ति किन्तु आत्मानं पण्डितं मत्वा सः पण्डितवत् आचरति पंडितः इव आचरति आचरति नाम व्यवहारं करोति भाषते तिष्ठति गच्छति आगच्छति आचरणं करोति सः तु वस्तुतः मूर्खः एव किन्तु सः पंडितः इव व्यवहारं करोति तत्रापि मूर्खः पण्डितायते इति प्रयोगः बालः अत्र किमस्ति उदाहरणं बालः प्रौढायते अस्माकं गृहेषु अपि बालाः सन्ति यदा बालाः कालक्रमेण वृद्धिं गच्छन्ति इत्युक्ते वर्धन्ते कदाचित् ते ज्येष्ठाः इव भाषन्ते अहो भवान् तु बालः कथं कश्चन यदा कश्चन ज्येष्ठः भाषते तथा त्वं भाषसे इति अस्माकं मनसि तादृशं स्फुरणं भवति तदा बालः प्रौढायते बालः प्रौढः नाम एल्डर् मेच्योर्ड् इति अर्थः प्रौढशाला इत्यपि कन्नड भाषायाम् अस्ति तदा बालः प्रौढः इव आचरति इति बालः प्रौढायते भक्तः दासायते कश्चन भक्तः अस्ति किन्तु सः भक्तः किं वदति नाहं भक्तः अहं तु दासः अहं तु भगवान् तव दासः अस्मि भक्तः दासायते भक्तः दासः इव आचरति इति अत्र कानिचन प्रसिद्धानि उदाहरणानि अहम् अत्र लिखितवान् अस्मिन् विषये यदि भवताम् अधिका जिज्ञासा अस्ति अधिकं ज्ञानं प्राप्तुं भवन्तः इच्छन्ति चेत् अत्र एकं संकेतमपि अत्र अहं स्थापितवान् चित्रपुर मठ तत्र पाठस्य संख्या अस्ति 74 एतं पाठं भवन्तः पठन्तु अस्मिन् विषये इतोपि विस्तरेण अत्र आङ्ग्लभाषया एव निरूपणं कृतं वर्तते तर्हि अत्र क्यै प्रत्ययस्य विषये किमपि प्रष्टव्यं वा अवकाशः अस्ति क्यै प्रत्ययस्य विषये भवत्सु कोऽपि एतस्य प्रत्ययस्य प्रयोगं कृत्वा किमपि वाक्यं वक्तुं शक्यते वा कोऽपि शक्यते वा मम ध्वनिः आं महोदय पण्डितायते अहं पदं ददामि पण्डितायते एकं वाक्यं कोऽपि वक्तुं प्रयत्नं करोतु छात्रः पण्डितायते नटनं कृत्वा छात्रः नटनं कृत्वा पण्डितायते उत्तमं वाक्यम् अस्तु इदानीं कृष्णायते कृष्ण नाम परमात्मा कृष्णः कृष्णायते कृष्णायते अपि वाक्यं मनसि आगच्छति वा कृष्णायते दुष्टः कृष्णायते दुष्टः कृष्णः अस्तु अहं पृच्छामि महाभारते कोऽपि कृष्णायते वा महाभारते कोऽपि कृष्णायते नाम कोऽपि कृष्णः इव आचरति वा
कोऽपि महाभारते कृष्णं विहाय अन्यत् पात्रं कोऽपि कृष्णः इव स्वयम् आचरति वा? प्रायः शकुनिः कदाचित् सः चिन्तयति यथा कृष्णः तन्त्रं रचयति तथैव अहमपि रचयामि, अहं तु कृष्णस्य अधिकं जानामि इति कदाचित् शकुनिः कृष्णायते इति वक्तुं शक्यते। जनकायते, जनकः नाम पिता, जनकायते। वाक्यं जनकायते, जनकायते। अनम्यूट कृत्वा वक्तुं प्रयत्नं। कोऽपि पुत्रः जनकायते अधिकारं युज्यते। पुत्रः अधिकारं प्राप्तुं जनकायते। अहं वदामि, अहम् उत्तरं वदामि, अहं संशयस्य परिहारं करोमि इति पुत्रः जनकायते। अहं धनस्य सम्पादनं करोमि, अहं धनस्य सम्पादनं करोमि इति पुत्रः जनकायते। ओहो, ओके, सम्यक् किल? कश्चन बालः अस्ति, सः इदानीमपि विद्यालयं गच्छति विद्याभ्यासार्थं, किन्तु गृहम् आगत्य अद्य आरभ्य अहमपि धनसम्पादनं करोमि इति सः बालः जनकायते। अस्तु, तर्हि एकवारम् अहं पुनः एतत् सुभाषितं वाचयामि। आशायाये दासास्ते दासाः सर्वलोकस्य, आशायाये दासास्ते दासाः सर्वलोकस्य, आशा येषां दासी तेषां दासायते लोकः इति अस्माकं ग्रन्थे प्रथमं सुभाषितम् अहम् इदानीमेव वदामि। प्रतिसुभाषितम् अस्माकं कण्ठे तिष्ठतु। ग्रन्थे अस्ति चेत् प्रयोजनं नास्ति, सुभाषितम् अस्माकं कण्ठे, मनसि, बुद्धौ, हृदये तिष्ठतु। कदापि अहं कमपि पृच्छामि एतत् सुभाषितं वदतु इति। अतः सुभाषितस्य सुभाषितानां कण्ठस्थीकरणं कर्तव्यं सर्वैः। सुभाषितानां कण्ठस्थीकरणं सर्वैः कर्तव्यम्। अस्तु, इदानीम् अग्रे गच्छामः। पुनः स्क्रीन् शेर् करोमि। तत्र द्वितीयं सुभाषितं नागरत्ना भगिनी भवती पठतु। अत्र केचन प्रश्नाः लिखिताः। कस्य लोकः दासायते, दासी इत्यस्य पर्यायपदं किम् अस्ति, दासायते इत्यत्र कः प्रत्ययः, तेषाम् इत्यस्य किं प्रातिपदिकम्, एतत् गृहकार्यं भवद्भिः अनन्तरं प्रेषणीयम्। अस्तु, इदानीं द्वितीयं सुभाषितं नागरत्ना भगिनी पठतु कृपया। आं महोदय। साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः, तीर्थं फलानि कालेन फलति। तत्र किम् अस्ति पदं फलति? तीर्थं फलति कालेन सद्यः साधु समागमः। सर्वदा प्रथमं कार्यं भवति, प्रथमं सोपानं भवति पदविभागः। किमर्थम् इत्युक्ते श्लोकेषु पदानि सन्धियुक्तानि भवन्ति, अतः पदानां विभजनं, सन्धिविच्छेदः, सन्धिविभजनं कर्तव्यं। तर्हि मया तत् कार्यं कृतं, ग्रन्थे अपि अस्ति। नागरत्ना भगिनी इदानीं पदविभागः एषः भागः पठ्यताम्। साधूनां दर्शनं पुण्यं तीर्थभूताः हि साधवः, तीर्थं फलानि कालेन फलति कालेन सद्यः साधु समागमः। साधु समागमः, साधु। इदानीं द्वितीयं सोपानम् अस्ति, प्रतिपदं कः अर्थः इति। साधूनां, साधुः नाम सज्जनः, तर्हि साधूनां सज्जनानां दर्शनम्, अवलोकनं, वीक्षणम् इति।
पुण्यम पुण्यम इत्यस्य किं पर्यायपदं शुभम अदृष्टम श्रेयः इति पुण्यम तीर्थभूताः तत्र पदद्वयम् अस्ति तीर्थभूताः समस्तं पदम् एतत् तीर्थभूताः तीर्थं नाम पुण्यस्थानम् इदानीं काशी अथवा रङ्गनाथस्वामी श्रीरङ्गपट्ने तत्र तीर्थस्थानं नाम पवित्रस्थानं तिरुपति शिरडी भूताः नाम स्वरूपाः तीर्थभूताः पुण्यस्थानस्वरूपाः तत् कथं कश्चन जनः अस्ति अन्यत्र किमपि स्थानम् अस्ति इत्युक्ते तस्मिन् पुण्यस्थाने यादृशी पवित्रता वर्तते तादृशी पवित्रता साधुजने अपि भवति इति अर्थः। पुनः वदामि तीर्थक्षेत्रेषु काचित् विशिष्टा पवित्रता भवति तादृशी पवित्रता सज्जनेषु अपि भवति अतः सज्जनः अपि तीर्थभूतः तीर्थस्वरूपः इति उच्यते तीर्थभूताः पुण्यस्थानस्वरूपाः हि अत्र हि इति अव्ययम् अस्ति निश्चयेन इति वक्तुं हि इति अव्ययम् निश्चयेन तादृशाः इति पुनः साधवः साधवः नाम सज्जनाः तीर्थं पुण्यस्थानं फलति अस्मिन् सुभाषिते फलति इत्येव क्रियापदमस्ति फलति नाम सिद्ध्यति अथवा सिद्धिं यच्छति इट यील्ड्स फ्रूट्स फल कोडुत्ते अंत अर्थः कालेन नाम समयेन सद्यः इदानीमेव सद्यः नाम तत् तत् क्षणमेव सकृत् इति तस्य पर्यायपदं सकृत् अट वन्स ಒಂದೇ ಕ್ಷಣದಲ್ಲಿ इति अर्थः साधु समागमः साधु नाम सज्जन समागमः नाम संगः साधु समागमः सज्जन संगः गुड कंपनी कंपनी ऑफ होली मेन इति अत्र प्रतिपदम् अर्थः इदानीम् अन्वयं पश्यामः साधूनां दर्शनं पुण्यं किमपि कर्तव्यमपि नास्ति केवलं साधूनां दर्शनं पुण्यमस्ति दर्शनेन अपि वयं पुण्यं प्राप्नुमः कीदृशाः एते साधवः तीर्थभूताः यथा तीर्थस्थानानि पवित्राणि भवन्ति तथैव साधुजनाः अपि पवित्रस्वरूपाः तर्हि इदानीम् एषः सुभाषितकारः किं करोति कंपैरिजन करोति तोलनं करोति तीर्थं कालेन फलति अस्तु यदि अहं किमपि तीर्थस्थानं गच्छामि मनसि भवतु अस्तु अहं कुत्र गच्छामि अहं रामेश्वरं गच्छामि तीर्थस्थानं पवित्रस्थानं पुण्यस्थानं तत् मयि परिवर्तनं झटिति भवति वा तत् क्षणमेव अहं परिवर्तितः भवामि वा नैव तत्र किञ्चित् कालं वासं कृत्वा तत्रादिकं व्यवहारम् अवगत्य तत् पवित्रस्थाने स्थित्वा मन्दं मन्दं कालेन मयि अपि परिवर्तनं भवति किन्तु साधु समागमः इत्युक्ते सज्जनानां संगः कंपनी ऑफ होली मेन तत् कथं फलति इत्युक्ते सद्यः फलति यदि कश्चन महान् जनः अस्ति यदि कश्चन परमभक्तः अस्ति साधु संगः होली कंपनी सत्संगः इति अतीव प्रभावकरी भवति सद्यः एव अस्माकं मनसि बुद्धौ हृदये परिवर्तनं भवति अतः तीर्थस्थानानाम् अपेक्षया सत्संगस्य बलम् अतीव अधिकम् अस्ति अतः सर्वेषु अपि भक्तिशास्त्रेषु एतदेव उच्यते अहं कथम् उत्तमः भवितुं शक्नोमि इत्युक्ते आदौ सत्संगः सज्जनानां संगः ये ज्येष्ठाः सन्ति ये वयसा ज्ञानेन न तु केवलं वयसेन ज्ञानेन भक्त्या श्रद्धया ज्येष्ठाः सन्ति वयसा सह बालकः अपि भवेत् कश्चन प्रहलादः ध्रुवः एते सर्वे बालकाः किन्तु भक्त्या श्रद्धया बुद्ध्या
ज्येष्ठाः परमपुरुषाः तेषां संगः यदि प्राप्यते तर्हि वयमपि परिवर्तिताः भवाम इति अस्य सुभाषितस्य तात्पर्यम्। भगिनी ग्रन्थे यदस्ति तत् तात्पर्यं पठति वा एकवारं? महोदय अहम् इदं पठामि। ತಾತ್ಪರ್ಯ: ಲೋಕದಲ್ಲಿ ತೀರ್ಥಕ್ಷೇತ್ರಗಳ ದರ್ಶನವು ಪುಣ್ಯ ಪ್ರಧಾನವಾದುದೆಂದು ಜನರು ಭಾವಿಸುತ್ತಾರೆ. ಆದುದರಿಂದಲೇ ತೀರ್ಥಯಾತ್ರೆಯು ಈ ದೇಶದಲ್ಲಿ ಅನುಷ್ಠಾನವಾಗಿ ನಡೆದು ಬಂದಿದೆ. ಸಜ್ಜನರ ದರ್ಶನವು ತೀರ್ಥ ಕ್ಷೇತ್ರದಂತೆಯೇ ಅಥವಾ ಅದಕ್ಕಿಂತಲೂ ಮಿಗಿಲಾದುದೆಂದು ಎಂದರೂ ತಪ್ಪಿಲ್ಲ. ಏಕೆಂದರೆ ತೀರ್ಥಕ್ಷೇತ್ರದ ದರ್ಶನ ಮಾಡಿದರೆ ಸಿಗುವ ಪುಣ್ಯದ ಫಲ ಮುಂದೆಂದೂ ಮುಂದಿನ ಜನ್ಮದಲ್ಲಿಯೂ ದೊರೆಯುತ್ತದೆ. ಸಜ್ಜನರ ದರ್ಶನದ ಫಲವಾದರೂ ಕೂಡಲೇ ಸಿಕ್ಕಿಬಿಡುತ್ತದೆ. ಆದುದರಿಂದ ತೀರ್ಥ ಕ್ಷೇತ್ರಕ್ಕಿಂತ ಸಜ್ಜನರೇ ಮಿಗಿಲಾದವರು ತಾನೇ. ಧನ್ಯವಾದः ಭಗಿನಿ. So now I'll tell why they have included two Subhashitam in every chapter of this Parichaya book. One, of course, for us to learn phenomenal things about our sampradaya, about our culture, about our rich heritage. But from a language perspective, what is the kind of skill that we are supposed to gain by this Subhashitam? One is memorization. See, in each Subhashitam there will be approximately 8 to 10 words. Now in 2 Subhashitam there will be 20 words. So as we keep memorizing the Subhashitam, it will add to our mental vocabulary of Sanskrit words, Samskrita padani. So ಅದಕ್ಕೆ ಅಂತ ನಾವು ಸುಭಾಷಿತ ಕಲಿಬೇಕು, ಸುಭಾಷಿತನ ಗಟ್ಟಿ ಮಾಡ್ಕೋಬೇಕು, ಸುಭಾಷಿತ ನಮ್ಮ ಮನಸ್ಸಲ್ಲಿ ಇರಬೇಕು. ಫಾರ್ ದಟ್ ಪರ್ಪಸ್ ವಿ ಹ್ಯಾವ್ ಟು ಬೈ ಹಾರ್ಟ್ ಕಂಠಸ್ಥೀಕರಣಂ ಕರ್ತವ್ಯಂ. ದ್ವಿತೀಯಂ ಅಸ್ತಿ, ವಾಟ್ ಇಸ್ ದ ಮೆಥಡ್ ವಿ ಆರ್ ಫಾಲೋಯಿಂಗ್ ಟು ಡಿಕೋಡ್ ಎನಿ ಶ್ಲೋಕ. ಅಸ್ಮಾಕಂ ಸರ್ವಮಪಿ ವಾಂಗ್ಮಯಂ, ಮ್ಯಾಕ್ಸಿಮಮ್ ಆಫ್ ಅವರ್ ವಾಂಗ್ಮಯಂ, ರಾಮಾಯಣಂ ಮಹಾಭಾರತಂ, तत्र ऋग्वेदः, काव्यानि, महाकाव्यानि, अन्यानि शास्त्राणि, आयुर्वेदशास्त्रम्, अष्टाङ्गहृदयं, धनुर्विद्याशास्त्रं, रसायनशास्त्रं, all the shastras, ours is an oral tradition. इत्युक्ते गुरुः उक्तवान्, शिष्यः श्रुतवान्, सः शिष्यः अनन्तरम् अन्यस्मै दत्तवान् तद् ज्ञानम्. Oral tradition. So for us to be able to listen, memorize and transmit that knowledge, therefore most of our knowledge system is composed in the form of these shlokas. But how to decode the shloka? Shloka will never be in the form of a straight sentence. Words will be here and there. That's why we have to do something called as anvayaha. Anvayaha means writing the same shloka in the form of a proper sentence. Proper sentence andre enartha? Subject, object, verb. Kartrupadam, karmapadam, kriyapadam. रामः वनं गच्छति. अत्र कर्ता अस्ति रामः, वनम् अस्ति कर्मपदं, गच्छति इति क्रियापदं. श्लोके कथं भवति? वनं गच्छति रामः इति श्लोके पदानां स्थानं भिन्नं भवति. अतः तत्र सन्धिकार्यं, विभजनं, प्रतिपदं कदार्थः, कः अर्थः, पुनः अन्वयरूपेण तस्य लेखनं. We have to get this skill. So we will do for so many shlokas in this Parichaya Grantha that will become very, very comfortable with decoding any shloka. Bhagavad Gita api shloka rupam asti. Ataha tatra kaha arthaha, katham padavibhajana, katham padavibhagaha, katham anvayakaranam ityadikam asmakam saralataya bhavishyati. Astu. Tarhi atra subhashitadvaye kopi prashnah asti va? Etavat paryantam kimapi prashtavyam va mitrani? Anything to ask? अस्तु, सर्वं स्पष्टम् इति अहं भावयामि. तर्हि अग्रे गच्छामः. इदानीं नूतनः विषयः पदसङ्ग्रहः इति नूतनः विषयः. तर्हि सुभाषितद्वयम् अस्माभिः दृष्टम्. अग्रे गच्छामः. अत्रापि अहं गृहकार्यं दत्तवान्. द्वितीयं सुभाषितम् आश्रित्य अत्र 5 प्रश्नाः लिखिताः. एतेषां प्रश्नानाम् उत्तराणि भवद्भिः लेखनीयानि.
अस्तु इदानीं पदसंग्रहः अस्ति इति अस्माकं ग्रन्थे अग्रिमः भागः अस्ति, किन्तु तस्मात् पूर्वं किञ्चित् भिन्नं विषयम् अहं प्रस्तोतुम् इच्छामि। तत्र कर्तरि प्रयोगः कर्मणि प्रयोगः इति प्रयोगाः त्रिविधः। कर्तरि प्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः च इति प्रवेशग्रन्थे अस्माभिः पठितं। कर्तरि प्रयोगस्य रूपाणि वयं सम्यक् जानीमः। अत्र पञ्चवाक्यानि लिखितानि, एतानि पञ्चवाक्यानि अस्माभिः अवगतानि, सरलानि वाक्यानि। किन्तु एतेषां वाक्यानां कर्मणि अपि शक्यते। किं कर्मणि प्रयोगः? कर्मणि प्रयोगः नाम किम् इति विषयमेव अधुना वयम् अवगच्छामः। इदानीम् अत्र प्रथमं वाक्यम् अस्ति, रामः ग्रामं गच्छति। भिन्नतया प्रथमं वाक्यं कर्तरि अस्ति, यदि कर्मणि एव एतद् वाक्यं लेखनीयं चेत् कथं भवति? रामेण ग्रामः गम्यते. First observe different examples and you will be able to make some pattern. ಏನಪ್ಪ ಇಲ್ಲಿ ಏನೋ ಒಂದು ರೀತಿ ಚೇಂಜ್ ಆಗ್ತಿದೆಯಲ್ವಾ? there is some common parameters that are getting changes. Observe in all the 5 sentences and then you will tell me. I will not tell you. You will tell me. Ramena ग्रामः गम्यते. Keep observing. द्वितीयं वाक्यम् अस्ति, बालकाः चित्रं पश्यन्ति. अहम् अत्र लिखामि बालकैः चित्रं चित्रं दृश्यते. बालकैः चित्रं दृश्यते. तृतीयं वाक्यम्, अध्यापकः गुरुं वन्दते. कर्मणि प्रयोगे वाक्यं कथं भवति? अध्यापकेन गुरुः वन्द्यते. अध्यापकेन गुरुः वन्द्यते. चतुर्थं वाक्यं, कुमारस्य श्यालः पूजां करोति. श्यालः नाम पत्न्याः सहोदरः, वैफ्स् ब्रदर् इति श्यालः. कुमारः इति कस्यचन नाम. कुमारस्य श्यालः पूजां करोति. तर्हि अत्र किं भवति? कुमारस्य श्यालेन पूजा क्रियते. पञ्चमं वाक्यं, मोहनः दौहित्राय कङ्कणं यच्छति. मोहनः दौहित्राय, दौहित्रः नाम पुत्र्याः पुत्रः, डाटर्स् सन्, पुत्र्याः पुत्रः, ग्राण्ड् सन्. तर्हि अत्र कर्मणि कथं भवति रूपं? मोहनेन दौहित्राय कङ्कणं दीयते. इदानीं किञ्चित् अवलोकनं कुर्वन्तु. सूक्ष्मतया परीक्षणं कुर्वन्तु. वामभागे कर्तरि प्रयोगे इत्यत्र 5 वाक्यानि सन्ति. कर्मणि प्रयोगे अपि 5 वाक्यानि सन्ति. अत्र एतयोः द्वयोः अपि गणयोः अर्थः समानः. रामः ग्रामं गच्छति, रामेण ग्रामः गम्यते. वाक्यद्वयस्य अपि अर्थः समानः, अर्थभेदः नास्ति, समानः अर्थः. द मीनिंग इज सेम, किन्तु वाक्यस्य रूपं भिन्नम्. अत्र किं परिवर्तनं जातम् इति भवन्तः वक्तुं प्रयत्नं कुर्वन्तु अधुना. कोऽपि? कर्मणि प्रयोगದಲ್ಲಿ ಕರ್ತೃಪದ ತೃತೀಯ ವಿಭಕ್ತಿಯಲ್ಲಿದೆ. कर्मपद क्षम्यताम् एकनिमिषम्. भगिनी किं वदति? कर्मणि प्रयोगದಲ್ಲಿ ಕರ್ತೃಪದ तृतीया विभक्तिदल्लिदे.
रामः रामेण, बालकाः बालकैः, अध्यापकः अध्यापकेन, श्यालः श्यालेन, मोहनः मोहनेन. उत्तमम्. अन्यत् किं भगिनि? कर्मपदವು प्रथम विभक्तियಲ್ಲಿದೆ. उत्तमं. ग्रामम् इति अत्र द्वितीया विभक्तिः, किन्तु कर्मणि प्रयोगे प्रथमा विभक्तिं प्राप्नोति. चित्रम्, अत्र भेदः नास्ति भगिनि. चित्रं चित्रम् इत्येव अस्ति. ಅದು ನಪುಂಸಕಲಿಂಗ ಸೇಮ್. उत्तमं. भवन्तः स्मरन्तु, नपुंसकलिङ्गपदानि कथं भवति? फलं फले फलानि, फलं फले फलानि. प्रथमा विभक्तिरूपं द्वितीया विभक्तिरूपं समानं भवति. अतः अत्र भेदः न दृश्यते. किन्तु वस्तुतः वाक्ये अत्र द्वितीया विभक्तिः अस्ति, अस्मिन् वाक्ये प्रथमा विभक्तिः उपयुक्ता अस्ति. अस्तु भगिनि. अन्यत् किं भगिनि? ಕ್ರಿಯಾಪದವು ಆತ್ಮನೇಪದಿಯಲ್ಲಿದೆ ಮಹೋದಯ. उत्तमम्. अत्र गच्छति, गच्छन्ति, करोति, यच्छति इति परस्मैपदी क्रियापदानि, वन्दते इति आत्मनेपदी. किन्तु अत्र तु सर्वाणि क्रियापदानि आत्मनेपदी रूपाणि एव सन्ति. गम्यते, दृश्यते, वन्द्यते, क्रियते, दीयते. उत्तमम्. एषः तृतीयः भेदः. प्रथमः भेदः अस्ति कर्तृपदं तृतीया विभक्तौ अस्ति. द्वितीयः भेदः अस्ति कर्मपदं प्रथमा विभक्त्याम् अस्ति. तृतीयः भेदः अस्ति क्रियापदम् आत्मनेपदी रूपे अस्ति. साधु. अन्यत् किं भगिनि? अन्यत् किमपि अस्ति वा? अन्यः कोऽपि किमपि वक्तुम् इच्छति वा? राधिका भगिनी सम्यक् भेदत्रयमपि सम्यक् लक्षयित्वा उक्तवती. ಯಾ ಅಂತ ಇಲ್ಲಿ ಸೇರಿಕೊಂಡಿದೆ ಅಂತ ಮೇಡಮ್ ಮಹೋದಯ. ओ वेरी गुड. राधिका भगिनी चतुर्थं भेदं वदति. अत्र यकारः दृश्यते. गम्यते, दृश्यते, वन्द्यते, क्रियते, दीयते. सर्वत्र यकारः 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 अस्ति. चतुर्थः भेदः कर्मणि प्रयोगे. उत्तमं भगिनी. अन्यत् किम्? कर्तरि प्रयोगः the subject is emphasized, and then in कर्तरि प्रयोगे subject is emphasized, like shown importance, and here Okay. in karmani prayogah the action is given important. Is that so? अस्तु. कर्तरि प्रयोग भगिनी वदति. इन कर्तरि प्रयोग सब्जेक्ट नाम कर्ता. अस्माकं संस्कृत भाषायां कर्ता इज इक्वल टू आंग्ल भाषायां सब्जेक्ट. कर्तरि प्रयोगे कर्तरि the word कर्तरि itself means कर्ता in सप्तमी विभक्ति. the कर्तृ शब्द भवन्तः पठितवन्तः किल? you all have learned the कर्तृ शब्द. कर्ता, कर्तारौ, कर्तारः, कर्तारं, कर्तारौ, कर्तॄन्. अस्य शब्दस्य सप्तमी विभक्ति रूपम् अस्ति कर्तरि. that means the emphasis is on subject कर्ता. the प्रयोगः is in the emphasis of subject. रामः, बालकाः, अध्यापकः, श्यालः, मोहनः. कः गच्छति? रामः. के पश्यन्ति? बालकाः. कः वन्दते? अध्यापकः. कः पूजां करोति? श्यालः. कः कङ्कणं यच्छति? मोहनः. the emphasis is on कर्ता. अतः कर्तरि. in that sense prayoga. in karmani the emphasis will be on karmapadam. रामेण गम्यते. कुत्र गम्यते? ग्रामः गम्यते. बालकैः दृश्यते. किं दृश्यते? चित्रं दृश्यते. अध्यापकेन वन्द्यते. कः वन्द्यते? गुरुः वन्द्यते. कुमारस्य श्यालेन क्रियते. का क्रियते? पूजा क्रियते. मोहनेन दौहित्राय दीयते. किं दीयते? कङ्कणं दीयते. द
The emphasis is on karma padam. Karma. Karma padasya shashti saptami vibhakti rupam asti karmani. All of you would have studied karman shabdah athava brahman shabdah. Brahma, brahmani, brahmani. Karma, karmani, karmani. Tasya saptami vibhakti rupam asti karmani iti. So the emphasis is on karma padam. The emphasis is on gramaha, chitram, guruhu, puja and kankanam. Atra emphasis is on ramaha, balakaha, adhyapakaha, shyalaha and mohanaha. Very good. Any other observation? I'll check if anybody is raising hands or anything. No. Okay. Any other observation? ಮೇಡಮ್ ಉದಯ, ಕಿಮ್ ಭಗಿನಿ, ಈಗ ನೀವು ವಿವರಿಸಿದ್ದು ಕನ್ನಡದಲ್ಲಿ ಹೇಳ್ತೀರಾ ಉದಯ? ಕನ್ನಡದಲ್ಲಿ ನನ್ನ ಕನ್ನಡದಲ್ಲಿ ದೋಷ ಇರುತ್ತೆ, ಅದು ಕ್ಷಮಿಸಿ. ಕರ್ತರಿ ಪ್ರಯೋಗದಲ್ಲಿ ಪ್ರಾಧಾನ್ಯತೆ ಕೊಡದ್ದು ಯಾರು ಕರ್ತಾ ಇದ್ದಾನೋ, ವಾಕ್ಯದಲ್ಲಿ ಯಾನು ಕರ್ತಾ ಇದ್ದಾನೋ ಅದಕ್ಕೆ ಪ್ರಾಧಾನ್ಯತೆ ಇರುತ್ತೆ. ಈ ಪ್ರಥಮ ವಾಕ್ಯದಲ್ಲಿ ರಾಮಃ ಗ್ರಾಮಂ ಗಚ್ಚತಿ, ಆ ಗಮನ ಕ್ರಿಯವನ್ನು ಯಾರು ಮಾಡ್ತಾ ಇರೋದು? ರಾಮಃ. ಅದಕ್ಕೆ ಪ್ರಾಧಾನ್ಯ. ಅದಕ್ಕೆ ಈ ಪ್ರಯೋಗದ ಹೆಸರು ಕರ್ತರಿ ಅಂತ. ಆದ್ರೆ ಕರ್ಮಣಿ ಪ್ರಯೋಗದಲ್ಲಿ ಪ್ರಾಧಾನ್ಯತೆ ಕೊಡೋದು ಎಲ್ಲಿಗೆ ಹೋಗ್ತಿರೋದು? ಆ ಕರ್ಮ ಪದಕ್ಕೆ. ಗ್ರಾಮ ಅನ್ನದೇ ಕರ್ಮಪದ ಈ ವಾಕ್ಯದಲ್ಲಿ, ಅದಕ್ಕೆ ಪ್ರಾಧಾನ್ಯ ಕೊಡೋದು. ಕರ್ತರಿ ಪ್ರಯೋಗದಲ್ಲಿ ಕರ್ತನಿಗೆ ಪ್ರಾಧಾನ್ಯ, ಕರ್ಮಣಿ ಪ್ರಯೋಗದಲ್ಲಿ ಕರ್ಮಪದಕ್ಕೆ ಪ್ರಾಧಾನ್ಯತೆ ಕೊಡದ್ದು. ಮಮ ಕನ್ನಡ ಭಾಷಾಯಾಂ ದೋಷಾಃ ಭವಂತಿ, ಭವಂತಃ ಕನ್ನಡ ಭಾಷಾಯಾಂ ನಿಪುಣಾಃ, ಅತಃ ಅಹಂ ಕ್ಷಂತವ್ಯಃ. ಸಮ್ಯಕ್ ನ ಜಾನಾಮಿ ಕನ್ನಡ ಭಾಷಾ. ಯಥಾ ಸಂಸ್ಕೃತಂ ಜಾನಾಮಿ ತಥಾ ಕನ್ನಡಂ ನ ಜಾನಾಮಿ. ಧನ್ಯವಾದ. ಬಟ್ ರಿಮೆಂಬರ್, ಇನ್ ಇಂಗ್ಲಿಷ್ ನೀವು ಇಂಗ್ಲಿಷ್ ಅಲ್ಲಿ ಕಲ್ತಿರ್ಬೋದು. ಇವಾಗ ಇದೇ ವಾಕ್ಯದನ್ನ ಕನ್ನಡದಲ್ಲಿ ಹೇಳ್ತೀರಾ? ರಾಮಃ ಗ್ರಾಮಂ ಗಚ್ಚತಿ ಕನ್ನಡದಲ್ಲಿ ಹೇಳಿ ಯಾರಾದ್ರು. ರಾಮನು ಗ್ರಾಮಕ್ಕೆ ಹೋಗುತ್ತಾನೆ. ಈ ದ್ವಿತೀಯ ವಾಕ್ಯ ಕನ್ನಡದಲ್ಲಿ ಹೇಳಕ್ಕಾಗತ್ತಾ? ರಾಮನಿಂದ ಗ್ರಾಮಕ್ಕೆ ಹೋಗಲ್ಪಟ್ಟಿತು ಅಲ್ಲ? ರಾಮನು ಗ್ರಾಮಕ್ಕೆ ಹೋಗಲ್ಪಟ್ಟನು. ಅದೇ ರೀತಿಯಲ್ಲಿ ಇಲ್ಲಿ ಸಂಸ್ಕೃತದಲ್ಲಿನೂ ಸ್ವಲ್ಪ ಮಟ್ಟಿಗೆ ನಮ್ಮ ಆಂಗ್ಲ ಭಾಷೆದಲ್ಲಿ ಕೂಡ ಆಕ್ಟಿವ್ ವಾಯ್ಸ್, ಪ್ಯಾಸಿವ್ ವಾಯ್ಸ್ ಅಂತಾನೂ ಇದೆ. ರಾಮ ಈಸ್ ಗೋಯಿಂಗ್ ಟು ದ ವಿಲೇಜ್. I don't know any English expert in this group. How do we tell passive voice of this? Rama is going to the village. Aham kashtam anubhavami आंग्ल भाषया अस्य explanation दातु. कन्नड भाषया तु भगिनी सम्यक् उक्तवती. अस्तु, तर्हि एतदेव किम् अस्ति? कर्तरि प्रयोगः, कर्मणि प्रयोगः. इदानीम् इतोपि पञ्चवाक्यानि पश्यामः. रामः ग्रामं गतवान्. अस्य कर्मणि प्रयोगे किं भवति? रामेण ग्रामः गतः. अत्रापि ऑब्जर्वेशन, परीक्षणं, सम्यक् अवलोकनं कुर्वन्तु. बालकाः क्षम्यतां, बालकः इति लिखामि. बालकः चित्रं दृष्टवान्. बालकेन चित्रं दृष्टम्. अध्यापकः पाठान् वन्दितवान् अस्ति वा? क्षम्यतां महोदय, इस् इट् द्रष्टुम् आर् दृष्टम्? अत्र वा? इस् इट् द्रष्टुम् आर् दृष्टम्? दृष्टं, द्रष्टं न दृष्टं. द पुनः ऋकारः अत्र. द्रु इति नास्ति, दृष्टं. दृष्टं. बालकेन चित्रं दृष्टम्. अहं द्रष्टम् इति उक्तवान् वा? इट् वास् मै डौट् सर्. बालकेन चित्रं दृष्टम्. अध्यापकः गुरुं वन्दितवान्. अध्यापकेन गुरुः वन्दितः. कुमारस्य श्यालः पूजां कृतवान्.
कुमारस्य श्यालः कुमारस्य शालेन पूजा कृता। पंचमं वाक्यं किं? मोहनः दौहित्राय कंकणं दत्तवान्। मोहनेन दौहित्राय कंकणं दत्तम्। अत्र किं किं परिवर्तनम् अभवत्? अन्यः उत्तरं वदेत्। पुनः राधिका भगिनी मास्तु, अन्यः कश्चन अथवा अन्या काचित् भगिनी। Anybody other than Radhika Bhagini? Okay, here also we have Ramaha is becoming Tritiya Vibhakti in Rame, in Karmani Prayoga. Good. But Excellent. then Gramam is again becoming the Prathama Vibhakti. Very good. And Gatavan, which is in the past tense, is become Gataha. ಹೋಗಲ್ಪಟ್ಟಿತು ಅಂತ ಹೇಳ್ಬೋದು, ಬಟ್ ಅದು ಅಷ್ಟೊಂದು ಸರಿ ಕಾಣಲ್ಲ ಕನ್ನಡದಲ್ಲಿ, ಬಟ್ ಅದು ಅರ್ಥ ಬರುತ್ತೆ. But take some other sentence and convert it into Kannada. Balakah chitram drishtavan or adhyapakah gurum vanditavan. Balakah chitram drishyati, I mean drishtavan. ಬಾಲಕನು ಚಿತ್ರವನ್ನು ನೋಡಿದನು, ಬಾಲಕನಿಂದ ಚಿತ್ರವನ್ನು ನೋಡಲ್ಪಟ್ಟಿತು. ಯಾಕಂದ್ರೆ ಚಿತ್ರ is now getting emphasis again in the Karmani Prayoga. So the first thing is Ramaha will become Ramena, Tritiya Vibhakti. Second Gramam will become Gramaha, Prathama Vibhakti. And Gatavan will become Gataha, which is in the past tense. Then Balakaha. Okay, somebody else wants to... Radhika. No. Ahameva vadami. Okay. Samyak. Prathama vibhaktihi tritiya vibhaktim prapnoti. Karmapadam dvitiya vibhaktitah prathama vibhaktim prapnoti. Ekam spashtikartum ichchami. Gatavan is also bhutakalah. Gataha is also bhutakalah. Yes. Both the pratyayas. Tavatukta pratyayah. अत्र तवतु प्रत्ययः अस्ति. गतवान्, पठितवान्, लिखितवान्. अत्र गतः, दृष्टं, वन्दितः इति क्तप् प्रत्ययः. Both are bhutakala सूचक pratyayas. Yes. And balakaha is again becoming the tritiya vibhakti as balakena. Chitram is again is going to be chitram only there because it's napunsakalinga. Drashtavan is drashtam. Drishtam. Drishtam. Again, that is in the past tense. Atra mama prashnaha bhagini. Here I wrote gataha. Okay, why should I not write here drishtaha? Why is it drishtam? Irregular, I think. I don't know. Mahodaya, adu napumsakalingaada karana drashtum. Chitram napumsakalinga. Gramaha iti pullingam, atah gataha iti pullingam. Chitram napumsakalingam, atah drishtam iti napumsakalingam. Kriyapada karma change agudu. Very good. Puja iti asti atra, atah atra krutam krutaha iti nasti, kruta iti asti. Puja krita. Good observation. Okay. Any other pattern? You don't have to explain each sentence. Any other pattern of change that you have identified? I think we have covered, more or less, we have covered. Others who are silent, I'm assuming you have understood, or you will again read, or you will again see the video, or you will ask doubts in the group. But it is important. If you have not understood for the first time, it is okay. I will also send an alternate explanation video if there is available in the internet. But this is not an optional component. You have to understand. Prayogaha iti ativa pradhanam vishayah asti. If we do not understand usage, sentence usage, we will never understand the story or shloka or subhashitam.
Not everything will be in kartari. Some will be in karmani. That is the style. Astu. So if I have to summarize, I have given a summary table here, friends. Karta, kartrupadam, kartari prayoge prathama vibhaktim prapnoti. Karmani prayoge tritiya vibhaktim prapnoti. Karma padam कर्तरि प्रयोगे द्वितीया विभक्तिं प्राप्नोति किन्तु कर्मणि प्रयोगे प्रथमा विभक्तिं प्राप्नोति क्रियापदं कथं भवति क्रियापदं सर्वदा प्रथमा विभक्त्यन्तं पदम् अनुसरति रामः वनं गच्छति रामः वनानि गच्छति एव वनानि अस्ति किल किमर्थं न गच्छन्ति रामः तु एकवचनम् अतः गच्छति will always follow Ramah. It will not follow the middle karma padam. Vanam gacchati, vanani gacchati, vane gacchati. Gacchati will always follow the word that is in prathama vibhakti. Prathama vibhakti antam. Yasya padasya ante prathama vibhakti asti. That means the word that is ending in prathama vibhakti. Kriya padam will always follow that word. Ityukte kartaram anusarati, kartrupadam anusarati. Whereas in karmani prayoga, the prathama vibhaktiyantam padam will become karma padam. If you see here, gramaha gataha, gramaha gamyate. Here the now gamyate will follow gramaha. Suppose this sentence was like this. I'll make a small change. Ramaha graman gacchati. Ramaha graman gacchati. Then this karmani prayoga will become how? Ramena gramaha. Graman is dvitiya vibhakti bahuvachanam. So prathama vibhakti bahuvachan is gramaha. Now kriya padam will be what? Ramena gramaha gamyate or Gamyante. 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 Remember, kriya padam will always follow the prathama vibhaktiyantam padam. Asmin vakye prathama vibhaktiyantam padam gramaha asti. Tad anusarena atra api bahuvachanam rupam gamyante iti. Idanim atra api lagu parivartanam karomi. Adhyapakaha gurun vandate. Tarhi atra kim bhavati kopi vadati va? Adhyapakena Guravaha vandyante. Guravaha vandyante. Gurun dvitiya vibhakti bahuvachanam. Guravaha prathama vibhakti bahuvachanam. Tari in this vakyam prathama vibhaktiyantam padam is guravaha. So kriya padam should follow guravaha. Guravaha is in bahuvachanam. So vandyate, vandyete, vandyante. So that should follow guravaha. Bahuvachanam ataha vandyante ityapi bahuvachanam. Tadeva aham atra likitavan. Karma padam anusarati. Atra prathama vibhaktiyantam padam. Then the other feature is tavatu pratyayah. Tavatu means this drishtavan, vanditavan, kritavan, which ends with van or vati. In strilinga vati. Some pratyayas, remember, some pratyayas are used only in kartari. Some pratyayas are used only in karmani. So tavatu pratyaya is used only in kartari. And tap pratyaya like gataha, gatam, drishtam, drishtaha, vanditaha, kritam, krita, dattam, datta, dattaha. These are all examples of tap pratyaya. This tap pratyaya is used only in karmani. But I should put a small star mark here and I should put a star mark here and say kintu apavadaha santi. Exceptions are there. There are some exceptions to this rule of tap pratyaya used in karmani. In some situation, tap pratyaya is also used in kartari. That we will learn. For every rule, there will always be exceptions. So the word for exception in Sanskritam is apavadaha. Apavadaha means exception. Apavadaha is equal to exception. Friends, manyaha mitrani etavat paryantam vishayaha spashtaha va iti jnatum asmabhihi abhyasaha kartavyaha. Therefore, I am introducing the third gruha karyam. That's all. Only 3 gruha karyam. So these 5 sentences, you have to do the prayoga parivartanam. In that all these sentences are there in kartari.
you should convert it to karmani. So till now, 3 gruha karyams are given. By when should you complete these 3 gruha karyams? Don't scold me. By tomorrow before 2 p.m. class. Any homework given on Saturday, you should complete by Sunday. Any homework given on Sunday, you will complete by Saturday, the following Saturday. So that there is some continuity. It will not take you more than 10 minutes, 10 to 15 minutes. So please, my humble request, Saptahante, weekend, Saptaha, week, Antaha, end, weekend, Saptahante, Gruha Karyam Kartavyam. Shanivasare Dattam Karyam, Bhanuvasare Kurvantu. Bhanuvasare Dattam Gruha Karyam Kartum Saptahasya Avakashaha. Any homework given on Sunday, you will have 6 days to complete. Any homework given on Saturday, sorry, you will have only 1 day to complete. So these 3 gruha karyams, please do so that the subject stays in our mind. Otherwise, it will evaporate. Shravanam, punaha nirgamanam. It will come through left ear, go through right ear. If you do Shravanam abhyasaha, then manasi tishtati, na nirgachati. Iti niyamaha. Astu. Mahodaya, this karmani and kartari in karmani prayoga, we saw it in lat lakara and in the past tense, right? It's also given in the other tenses. It can be there in all the lakaras. All the lakaras. So that we don't get scared. First, we are taking simple use case scenarios. But in Parichaya, if you open the contents page, please open the contents page. In English version, Anukramanika iti contents page asti kila. Tatra, please see Panchamaha Pataha, what is written, Karmani Prayogaha Vartamana Kalaha. Okay. Then Shashtaha Pataha is written, Karmani Prayogaha Ktapratyaha. Then Saptamaha Pataha is written, Karmani Prayogaha Bhuta Kalaha. Then Ashtamaha Pataha is written, Karmani Prayogaha Lot Lakaraha. Then Dashamaha Pataha is Bhave Prayogaha, the third type of usage. So if you see, Parichaya is going to make us experts in Karmani Prayogaha. Pravesha, the first level, was only Kartari Prayoga. Parichaya is grilling into us in all lakaras, in all pratyas, Karmani Prayoga. That's why only Karmani Prayoga, Karmani Prayoga, Karmani Prayoga, Karmani Prayoga is written in the main contents page. Other aspects are also there in each lesson, but what is that new element that we have to master? Karmani Prayoga. So we will learn step by step. Actually, this Karmani Prayoga had to be introduced only in the 5th chapter as per our syllabus, but I have brought it ahead of time because the next component called Pada Sangraha has some expectations that little bit of Karmani Prayoga pre-knowledge is useful for us when we come to that Abhyasaha. Therefore, I preponed it with simple examples of using only Vartamana Kalaha and Ktavatu Pratyaya. Did I answer your question, Bhagini? Uttaram dattavan va? Mahodaya. Anyesham kimapi uttaram asti va? Dhanyavada. Mama पाठ्यक्रमानुगुणं पाठ्यक्रमम् आश्रित्य महं यत् चिन्तितवान् अस्तु अद्य 8:00 सार्धनववादपर्यन्तम् एतान् विषयान् बोधयामि इति अहं किञ्चित् अधिकं चिन्तितवान्, किन्तु अहम् अधुना चिन्तयामि यत् पर्याप्तम् इति. अधुना अस्माकं मनसि कर्तरि कर्मणि प्रयोगस्य ज्ञानं सम्यक् मनसि तिष्ठतु. अतः अत्र एव अद्यतनं पाठम् अहं समापयामि. पुनः श्वः 2:00 सार्धत्रिवादनपर्यन्तम् अस्माकं 7मः पाठः भविष्यति. तस्मात् पूर्वम् एतत् गृहकार्यत्रयं, प्रथमं गृहकार्यमस्ति आशायाः इति सुभाषितम् आश्रित्य, द्वितीयं गृहकार्यमस्ति साधु समागमः इति द्वितीयं सुभाषितम् आश्रित्य 5 प्रश्नाः, तृतीयं गृहकार्यमस्ति कर्तरिप्रयोगतः कर्मणि प्रयोगं प्रति वाक्यस्य परिवर्तनम्. I think you will scold me for giving Gruha Karyam, but there is no shortcut to learning. Abhyasaha avashyakaha. Please try your best. Any homework given on Saturday, complete by Sunday. Any homework given on Sunday, complete by Saturday. Abhyasena vina
ज्ञानस्य प्राप्तिः न भवति. नागरत्न भगिनी. महोदय ಇದು ಹೋಮ್ವರ್ಕ್ ಡೀಟೇಲ್ಸ್ ಕಳಿಸ್ತಿರಲ್ಲ ಈಗ? टिप्पणी अहं टिप्पणी प्रेषयामि किल PDF मध्ये. Always all the homework elements will be in purple color in the document. I will follow that same color code. Purple color यद्यद् अस्ति document मध्ये टिप्पण्यां तद् गृहकार्यम्. So you will be clear. Anything written in purple color, you have to do it as Gruhakaryam. And I will number 1, 2, 3, and I'll tell you how many Gruhakaryams are there in today's lesson. Immediately after this class, I will send the tippani. Astu tarhi Shanti mantram uktva recording स्थगयामि. Om sarve bhavantu sukhinah sarve santu niramayah sarve भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांतिः. हरिः ओम स्वस्ति.